अष्ट अष्टवर्गः त्रिवर्गः अपि च तिस्रः विद्याः इत्येवम् एतत् सर्वं दृष्टम् अस्माभिः। तथैव अग्रे इन्द्रियाणां जयं बुद्ध्या षाड्गुण्यं दैवमानुषं कृत्यं विंशतिवर्गं च तथा प्रकृतिमण्डलम्। अग्रे अनुवर्तयति सः। इत्युक्ते एतत् सर्वं भवान् सम्यक् पश्यन् अस्ति खलु इति सः पृच्छन् अस्ति। इत्युक्ते एतेषां निर्वहणं सर्वं भवता सम्यक् करणीयं तत् कुर्वन् अस्ति खलु इति। तत्र दशवर्गः पञ्चवर्गः सप्तवर्गः अष्टवर्गः त्रिवर्गः इत्येवं रीत्या अनेके विषयाः तत्र उक्ताः। इदानीं पुनः वदति इन्द्रियाणां जयं बुद्ध्या षाड्गुण्यं इन्द्रियाणां जयं बुद्ध्या बुद्ध्या इन्द्रियाणां जयं तत्र एतत् इन्द्रियाणां जयम् इति द्वितीया विभक्तौ अस्ति। यतोहि अग्रे यथावत् अनुमन्यसे इति अनुमन्यसे इति क्रियापदमग्रे प्रयुक्तं तस्य कर्मत्वेन इन्द्रियाणां जयम् इति उक्तं तत्र। अतः बुद्ध्या इन्द्रियाणां जयं बुद्ध्या इन्द्रियाणां जयः कर्तव्यः इत्युक्ते इन्द्रियाणां नियन्त्रणं करणीयं बुद्ध्या। तत्र इन्द्रियेषु मनः अपि अन्तर्भवति। तत्र पञ्च अन्तरिन्द्रियाणि एवमेव क्षम्यतां पञ्च बहिरिन्द्रियाणि एकम् अन्तरिन्द्रियं मनः इत्येवम् एतेषां सर्वेषामपि इन्द्रियाणां नियन्त्रणं बुद्ध्या करणीयम्। एवं रीत्या बुद्ध्या इन्द्रियाणां जयं कुर्वन् अस्ति खलु इति। षाड्गुण्यं दैवमानुषं दैवं षाड्गुण्यं तत्र तत् किम् इति अग्रे तत्र उच्यते। तत्र सन्धिना विग्रहो यानम् आसनं द्वैधमाश्रयः। एते षड्गुणाः इति। सन्धिः विग्रहः यानम् आसनं द्वैधम् आश्रयः। सन्धिः इत्युक्ते तत्र शत्रवः ये सन्ति शत्रवः इत्युक्ते शत्रुराजाः ये सन्ति तैः सह सन्धिः। सन्धिः इत्युक्ते तत्र एग्रीमेण्ट् इति वदन्ति खलु तथा। तथैव विग्रहः विग्रहः इत्युक्ते युद्धं। तथैव यानम् इत्युक्ते प्रयाणं। तत्र यानम् इत्युक्ते बहुभिः कारणैः भवितुमर्हति। दण्डयात्रापि भवितुमर्हति दिग्विजयः भवितुमर्हति। आसनम् आसनम् इत्युक्ते एकत्र स्थितिः। द्वैधं द्वैधम् इत्युक्ते भेदः इत्युक्ते द्वौ शत्रौ यदि स्तः तर्हि तयोर्मध्ये यथा भेदः उत्पद्येत तयोर्मध्ये यथा वैरम् उत्पद्येत तथा यत् क्रियते तदेव द्वैधम् इति। आश्रयः आश्रयः इत्युक्ते ये शरणागताः भवन्ति अथवा ये आश्रयं प्रार्थ्य आगच्छन्ति तेभ्यः आश्रयदानम् इत्येते षड्गुणाः एतेषां पालनं कुर्वन् अस्ति खलु इत्युक्ते षाड्गुण्यस्य पालनं कुर्वन् अस्ति खलु इति। षाड्गुण्यं दैवमानुषं कृत्यं तत्र दैवं किं मानुषं किम् इति अत्र उच्यते। तत्र
एतत् दैवमानुषं किम् इत्युक्ते दैवं व्यसनं तथैव मानुषं व्यसनम् इति। व्यसनम् इत्युक्ते कष्टं, समस्या। तत्र अस्माभिः यानि कष्टानि अनुभूयन्ते अथवा अस्माभिः याः समस्याः अनुभूयन्ते ताः समस्याः द्विधा भवितुमर्हन्ति। दैव्यः समस्याः, मानुष्यः समस्याः इति द्विधा समस्याः भवितुमर्हन्ति। तत्र दैवम् इत्युक्ते किम्? अस्माकं मनुष्याणां तत्र नियन्त्रणं नास्ति, अपि तु भगवतः नियन्त्रणं तत्र भवति। यथा हुताशनः, जलं, व्याधिः, दुर्भिक्षः, मरकः इत्येवं षट् कष्टानि दैवानि कष्टानि भवन्ति। इत्युक्ते एतानि कष्टानि भगवता एव दीयन्ते। भगवता दीयन्ते इत्युक्ते भगवान् कष्टं ददाति इति न, मनुष्याणां तत्र नियन्त्रणं नास्ति इत्यर्थः। तत्र किमुक्तं? हुताशनः इत्युक्ते अग्न्यपघातः। तत्र अग्न्यपघातः इत्युक्ते यत्र कुत्रापि भवितुमर्हति। वने तत्र दावाग्निः भवितुमर्हति, अथवा यत्र कुत्रापि अग्निना यत्र आपत् सम्भवति तत्र मनुष्याणां नियन्त्रणं कदाचित् न भवति, तत् दैवाधीनं भवति। अतः हुताशनः, हुताशनः इत्युक्ते अग्निः इत्यर्थः। इत्युक्ते अग्निना सम्पद्यमाना आपत्, एतदेकं। तथैव जलं, जलम् इत्यत्र प्रवाहः स्यात्, अतिवृष्टिः स्यात्, एते सर्वेपि मनुष्यैः नियन्त्रयितुं न शक्या। इत्युक्ते एतानि कष्टानि मनुष्यैः नियन्त्रयितुं न शक्यानि। एतत् सर्वं दैवाधीनं भवति। तत्र अतिवृष्टिः भवति, कदाचित् प्रवाहः भवति, पुनः कदाचित् तत्र इदानीं सुनामि इत्यादिकं यदुच्यते, चण्डमारुतः अथवा जलप्रलयः। जलप्रलयः इत्युक्ते तत्र जलेन भूप्रदेशः यदि आवृतः भवति, तादृशी स्थितिरपि आपद्जनिका स्थितिः। तत्रापि मनुष्याणां नियन्त्रणं नास्ति, तदपि दैवाधीनम्। अतः जलम् इति एतद् द्वितीयं। व्याधिः, व्याधिरपि कदाचित् दैवाधीनं भवति, मनुष्यैः तस्य निवारणं कर्तुं न शक्यते। तथैव दुर्भिक्षं, दुर्भिक्षम् इत्युक्ते तत्र जलम् इत्यत्र अतिवृष्टिः अथवा प्रवाहः इति यथा उक्तं तथैव तस्य विपरीतमेतत्। इत्युक्ते वृष्टिरेव नास्ति, तेन कारणेन सस्यानि न वृद्धानि, सस्यानि न वर्धन्ते, तेन कारणेन आहारः अपि न प्राप्यन्ते, आहारः न उत्पाद्यन्ते, तेन कारणेन दुर्भिक्षं भवति। दुर्भिक्षम् इति शब्दस्य वस्तुतः अर्थः तत्र कोऽपि भिक्षामपि प्राप्तुं न शक्नोति इति। किमर्थं प्राप्तुं न शक्नोति इत्युक्ते तत्र भिक्षां दातुमपि कस्यापि समीपे किमपि नास्ति। इत्युक्ते विशेषरूपेण तत्र आहारः न भवति, जलं न भवति, एतादृशी स्थितिः एव दुर्भिक्षम् इत्युच्यते। तथैव मरकः, मरकः इत्युक्ते इदानीं वयं कोरोना इति यत् पश्यामः तादृशमेव, महामारी इति, एपिडेमिक् अथवा पेण्डेमिक् इति यदुच्यते तादृशं। तदपि सम्पूर्णतया मनुष्याणां नियन्त्रणे न भवति, तदपि दैवाधीनं भवति इति। एतेन कारणेन एते षट् अथवा एतानि षड्विधानि कष्टानि अथवा एताः षड्विधाः आपदः, दैव्यः आपदः अथवा दैवानि कष्टानि इति परिगण्यन्ते। दैवानि व्यसनानि, अत्र व्यसनम् इति व्याख्याने व्यसनम् इति शब्दस्य प्रयोगः कृतः। व्यसनम् इत्युक्ते सङ्कटं, कष्टम् इति। एवमेव मनुष्यैः उत्पाद्यमानानि व्यसनानि षट् भवन्ति।
तानि कानि इति चेत् आयुक्तकेभ्यः चोरेभ्यः परेभ्यो राजवल्लभात् पृथिवीपतिलोभाश्च व्यसनं मानुषं त्विदम्। मानुषं व्यसनम् इति एतद् भवति। आयुक्तकाः इत्युक्ते राज्ञा नियुक्ताः अधिकारिणः, स्वयं राजानः न, अथवा राज्ञः सैनिकाः इति न, राज्ञा ये अधिकारिणः नियुक्ताः विभिन्नकार्येषु ते अधिकारिणः एव आयुक्तकाः। तेभ्यः याः समस्याः उत्पाद्यन्ते अथवा तैः याः समस्याः उत्पाद्यन्ते, तेभ्यः याः समस्याः जायन्ते, ताः समस्याः मानुष्यः समस्याः इत्यत्रैव अन्तर्भवन्ति। इत्युक्ते एतत् मनुष्याणाम् अधीनं। तथैव चोरेभ्यः यत् व्यसनं जायते, चोरेभ्यः यत् कष्टं जायते, तदपि मनुष्य अधीनं। परेभ्यः, परे इत्युक्ते शत्रवः इत्यर्थः। ये केपि भवितुमर्हन्ति शत्रवः, इत्युक्ते अस्माकं द्वेषिणः ये भवन्ति, ये अस्मान् द्विषन्ति, तादृशेभ्यः यत् व्यसनं जायते तादृशं व्यसनं भवति परेभ्यः जायमानं व्यसनं। तथैव राजवल्लभात्, राज्ञः ये आप्ताः सन्ति, राज्ञः ये प्रियाः सन्ति, ते कदाचित् कष्टं जनयन्ति। तथैव पृथिवीपतिलोभात् च, तत्र पृथिवीपतिलोभात् इत्युक्ते पृथिवीपतिः इत्युक्ते राजा, स्वयं राजापि कदाचित् लोभेन तत्र कष्टं जनयितुम् अर्हति। स्वयं राजा कष्टं जनयेत्, राज्ञः वल्लभाः कष्टं जनयेयुः, अथवा राज्ञा नियुक्ताः अधिकारिणः कष्टं जनयेयुः, अन्ये शत्रवः कष्टं जनयेयुः, तथैव चोराः कष्टं जनयेयुः। एवं एतेभ्यः यानि कष्टानि जायन्ते तानि सर्वाण्यपि मानुषानि भवन्ति, इत्युक्ते मनुष्याधीनानि भवन्ति। इत्येवं 6 मानुषानि व्यसनानि, 6 दैवानि व्यसनानि एतेषां निर्वहणं करोति खलु। इत्युक्ते मानुषानि व्यसनानि यानि सन्ति तेषां निग्रहणं कथं? मनुष्याणां निग्रहः कर्तव्यः। इत्युक्ते एतादृशानि व्यसनानि ये जनयन्ति मनुष्याः तेषां निग्रहः कर्तव्यः। दैवानि व्यसनानि यानि सन्ति तेषां निग्रहः कथं? यदा समस्याः जायन्ते तदानीं तदर्थं तत्र सिद्धता भवेत्। इत्युक्ते यदा व्यसनं जायते तदानीं व्यसनात् जनान् रक्षितुं तत्र व्यवस्था भवेत्, राज्ञः सिद्धता भवेत्। सर्वप्रयत्नेन राजा जनान् अथवा प्रजाजनान् व्यसनात् रक्षितुं प्रयतेत इति एतत् सर्वं भवान् कुर्वन् अस्ति खलु इति रामः भरतं पृच्छति। तथैव षाड्गुण्यं दैवमानुषं कृत्यम्, अग्रे तत्र कृत्यम् इत्युक्ते किम् इत्युक्तम्? एतत् सर्वमपि पारिभाषिकं पदं भवति। तत्र दैवं मानुषम् इति, दैवम् इति शब्दस्य वस्तुतः देवेन कृतम् अथवा देवस्य इदम् इत्यर्थः भवति। इत्युक्ते दैवम् इत्युक्ते तत् व्यसनमेव भवेत् इति वस्तुतः नियमः नास्ति, किन्तु तत्र धर्मशास्त्रे दैवम् इति शब्दस्य दैवं व्यसनम् इत्यर्थे प्रयोगः कृतः। तथैव मानुषम् इति यदा उक्तं तत्र मानुषं व्यसनम् इत्यर्थे प्रयोगः कृतः। तेन कारणेन अत्र एतानि पदानि सर्वाण्यपि पारिभाषिकपदरूपेण स्वीक्रियन्ते। तथैव तत्र षाड्गुण्यम् इत्युक्तं। षाड्गुण्यम् इत्युक्ते षण्णां गुणानां समुदायः इति वक्तव्यं। तत्र 6 गुणाः के इति चेत् 6 गुणाः एकेपि भवितुमर्हन्ति। तथा वस्तुतः 6 इति न, गुणानां वयं गणनां कुर्मः चेत् तत्र अगणिताः गुणाः भवितुमर्हन्ति। गुणानां इयत्ता नास्ति।
इत्युक्ते गुणाः इयन्तः एव इति वयं नियमयितुं न शक्नुमः। गुणानाम् इयत्ता नास्ति। तेन कारणेन तत्र षाड्गुण्यमिति अत्र यदुच्यते तत् धर्मशास्त्रेषु तत्र केषाञ्चित् चितानां केषाञ्चित् अथवा परिगणितानां केषाञ्चित् गुणानां तत्र समुदायः अथवा तेषां तत्र निर्देशः कृतः। तेषां तान् गुणान् उद्दिश्य षाड्गुण्यम् इति प्रयोगः अपि कृतः। तदपि तत्र पारिभाषिकपदरूपेण प्रयुज्यते। एवञ्च षाड्गुण्यं दैवमानुषं कृत्यम् इति अग्रिमम्। तत्र कृत्यम् इत्यत्र किं किम् अन्तर्भवति इत्युक्ते अलब्धवेतनो लुब्धः मानी चाप्यवमानितः। तत्र किं पदम् इति स्पष्टं न ज्ञायते। कोपितोऽकस्मात् तथा भीतश्च भीषितः भेद्याः शत्रौ चत्वारो नृपकृत्यमिदं स्मृतम्। इत्युक्ते नृपाणां कृत्यं नृपाणां कार्यं किम् इति अत्र उच्यते। एकक्षणम्। अलब्धवेतनः लुब्धः इत्युक्ते राज्ञा के पीडिताः भवितुमर्हन्ति इत्युक्ते तत्र राजा यदि सम्यक् निर्वहणं न करोति तर्हि तेन कस्य कस्य कष्टं भवितुमर्हति इति। अलब्धवेतनः लुब्धः तथैव अवमानितः मानी। कश्चित् लुब्धः अस्ति, लोभी कश्चित् अस्ति, किन्तु सः वेतनं न प्राप्तवान्। वेतनं यदि न प्राप्यते तर्हि सामान्याः अपि कुप्यन्ति, ते रुष्टाः भवन्ति राज्ञः विषये। किन्तु एषः तु स्वयं लोभी अस्ति, तादृशः वेतनं न लब्धवान्, वेतनं न प्राप्तवान्, इत्युक्ते अलब्धवेतनः लुब्धः। इत्युक्ते एषः राज्ञः समस्यां जनयितुं शक्नोति इति, समस्यां जनयितुम् अर्हति। मानी च अवमानितः, अवमानितः मानी, मानी इत्युक्ते अहङ्कारी इत्यर्थः। कश्चित् निरहङ्कारी अपि अवमानितः चेत् सः यः अवमाननं कृतवान् सः तस्य विषये तस्य असमाधानं भवति, तस्य विषये तस्य कोपः रोषः भवति। किन्तु अयं कश्चित् मानी अस्ति, अहङ्कारी अस्ति, तादृशस्तु अवश्यमेव राज्ञः विषये कुपितः भवति। क्रुद्धश्च कोपितो कस्मात्, तत्र क्रुद्धः इति शब्दः प्रायः। क्रुद्धश्च कोपितः अकस्मात् तथा भीतश्च भीषितः। क्रुद्धः कोपितः अकस्मात्, कश्चित् स्वयं क्रुद्धः, क्रुद्धः इत्युक्ते कोपशीलः इत्यर्थः। सामान्याः अपि कदाचित् अन्यैः कोपिताः सन्तः सामान्याः अपि कदाचित् तेषां विषये दीर्घकालं यावत् तत्र कोपं दर्शयन्ति। सामान्यः अपि कोपं न सहन्ते, किन्तु कश्चित् स्वयं क्रुद्धः अस्ति। तादृशः यदि राज्ञा कोपितः, तस्य कोपः यदि राज्ञा जनितः, तर्हि सः समस्यां जनयितुम् अर्हति। तथैव भीतश्च भीषितः, कश्चित् भीतः अस्ति, भीतः इत्युक्ते भीरुः इत्यर्थः। इत्युक्ते स्वभावतः सः भीरुः, भयशीलः स्वभावतः। सः यदि राज्ञा भाय्यते, सः यदि राज्ञा भीषितः भवति, इत्युक्ते राजा यदि तस्मिन् भयम् उत्पादयति, तर्हि सोऽपि किमपि तत्र राज्ञः समस्यां जनयितुं शक्नोति। भेद्याः शत्रौ चत्वारः नृपकृत्यमिदं स्मृतम्।
ते शत्रौ भेद्याः इत्युक्ते तात्पर्यं किम् इत्युक्ते एते शत्रुषु भेदं जनयितुं शक्नुवन्ति इत्युक्ते एतस्य राज्ञः विषये ते तत्र शत्रुपक्षं गत्वा तत्र एतस्य राज्ञः विरुद्धं यत्किञ्चित् उक्त्वा एतस्य राज्ञः शत्रुषु एतस्य राज्ञः विषये यथा द्वेषः उत्पद्येत तथा कर्तुम् अर्हन्ति अथवा तेषां साहाय्यं कर्तुम् अर्हन्ति। अतः एतेषां विषये राज्ञा जागरूकैः भवितव्यम् इत्युक्ते एतेषां सुष्ठु निर्वहणं राज्ञा करणीयम् इति अत्र वदति। ततः परं 20 वर्गञ्च तत्र पूर्वम् 8 वर्गः 7 वर्गः 5 वर्गः इत्येवं विविधाः विषयाः उक्ताः। इदानीं 20 वर्गः इति उच्यते। तत्र 20 वर्गाः के के इति चेत् बालः वृद्धः तत्र व्याख्याने तत् सर्वम् उक्तमस्ति। बालः वृद्धः दीर्घरोगी तथा ज्ञातिबहिष्कृतः भीरुकः भीरुजनकः लुब्धः लुब्धजनस्तथा विरक्तप्रकृतिश्चैव विषयेष्वतिशक्तिमान् अनेकचित्तमन्दश्च देवब्राह्मणनिन्दकः दैवोपहतकश्चैव दैवनिन्दक एव वा दुर्भिक्षव्यसनोपेतः बलव्यसनसंयुतः अदेशस्थो बहुरिपुः युक्तः तत्र तत्र अग्रे किमपि पदमस्ति कालेन युक्तः कालेन यश्च वै सत्यधर्मरतश्चैव 20 पुरुषाः अमी एतैः सन्धिं न कुर्वीत तत्र एतावन्तः ये सन्ति एतैः सह सन्धिः न कर्तव्यः इति अत्र ये तत्र सूचिताः अनेकचित्तः मन्दः देवब्राह्मणनिन्दकः इत्येवं तत्र बहवः जनाः तत्र उक्ताः इत्युक्ते बहुविधाः जनाः उक्ताः। एतेषां विषये कदापि एतैः सह कदापि सन्धिः न कर्तव्यः एतैः सह विग्रहः एव कर्तव्यः इति। तत्र एतद्विषये विशेषरूपेण तु तत्र धर्मशास्त्रादेव ज्ञातव्यम्। अत्र तु व्याख्याने तु सामान्यरूपेण केवलम् एतेषाम् आवलिः दत्ता एतद्विषये किमर्थम् इत्यादि विवरणम् अत्र व्याख्यानेऽपि न कृतम्। एते सर्वे धर्मशास्त्रस्य इत्युक्ते तत्र स्पष्टरूपेण वक्तव्यं चेत् अर्थशास्त्रस्य तत्र चाणक्येन यत् अर्थशास्त्रम् उक्तं तत्र अथवा तत्सदृशेषु अन्येषु ग्रन्थेषु एतेषां विस्तृतं विवरणं प्राप्यते। येषां विशेषरुचिरस्ति ते कृपया तत्रैव पश्यन्तु यतोहि अन्यथा तत्र अतीव विस्तरः करणीयः भवति। अत्र तथा प्रकृतिमण्डलम् इत्युक्ते प्रकृतिः इति शब्दस्य प्रजाः इत्यर्थः। प्रकृति इति शब्दस्य बहवः अर्थाः सन्ति। अत्र प्रकृतयः इत्युक्ते प्रजाः इति प्रकृतिमण्डलम् इत्युक्ते प्रजावर्गः इत्युक्ते एतेषां सर्वेषां तत्र निर्वहणं करणीयमिति तत्र अन्वेति सर्वमपि। अग्रे यात्रादण्डविधानञ्च यात्राविधानं दण्डविधानञ्च यात्राविधानम् इत्युक्ते यात्रार्थं गमनं। तत्र यात्रा इति कदाचित् दण्डयात्रा भवितुमर्हति। विशेषरूपेण यात्रा इत्युक्ते दण्डयात्राम् उद्दिश्यैव वदन्ति। तत्र साम्राज्यविस्तरणार्थम् अथवा दुष्टानां राज्ञां निग्रहणार्थं दण्डयात्रा अथवा दिग्विजयः इति यः क्रियते
तदेव यात्राविधानम् इति। तथैव दण्डविधानं, दण्डविधानं तु अपराधिभ्यः, ये अपराधिनः भवन्ति तेभ्यः दण्डविधानम्। द्वियोनि सन्धिविग्रहौ, सन्धिः विग्रहश्च। तत्र योनिः इति शब्दस्य यशसः मूलम् इत्यर्थः, प्रगतेः मूलम् इत्यर्थः, अथवा प्रगतेः कारणम् इत्यर्थः। सन्धिविग्रहश्च इत्युक्ते कैश्चित् सः सन्धिः कर्तव्यः, कैश्चित् सः विग्रहः कर्तव्यः। विग्रहः इत्युक्ते युद्धम्। यत्र सन्धिः कर्तव्यः तत्र सन्धिः कर्तव्यः, यत्र विग्रहः कर्तव्यः तत्र विग्रहः कर्तव्यः। इत्युक्ते एतद्वयमपि यशसः मूलं भवति इति। कच्चिदेतान् महाप्राज्ञ यथावत् अनुमन्यसे, एतत् सर्वं यथावत् अनुमन्यते खलु भवान्। इत्युक्ते अनुमन्यते इत्युक्ते एतत् सर्वं यथोचितं करोति खलु इति। अत्र यत् यथा येन प्रकारेण करणीयं तत् तेन प्रकारेणैव करोति खलु इति पृच्छति। अनन्तरं मन्त्रिभिस्त्वं यथोद्दिष्टं चतुर्भिस्त्रिभिरेव वा कच्चित् समस्तैर्व्यस्तैश्च मन्त्रं मन्त्रयसे बुधा। मन्त्रिभिः सह मन्त्रणं करणीयम् इत्युक्ते मन्त्रालोचनं करणीयम् इति अत्र वदति। कथं करणीयं? यथोद्दिष्टम् इत्युक्ते यत् उद्दिष्टम् इत्युक्ते यत्किञ्चित् तत्र कर्तुमिष्टम् अथवा यत्किञ्चित् प्रजाहितनिमित्तं कर्तुमिष्टं तदेव उद्दिष्टम्। तस्मिन् विषये चतुर्भिः वा मन्त्रणं करणीयम् इति। चतुर्भिः मन्त्रिभिः सह अथवा त्रिभिः मन्त्रिभिः सह करणीयं तत् समस्तैः व्यस्तैश्च इत्युक्ते एकवारम् एकैकेन मन्त्रिणा सह चर्चा करणीया, मन्त्रणं करणीयं। ततः परं सह मिलित्वा मन्त्रणं करणीयं। समस्तैः इत्युक्ते मिलितैः इत्यर्थः, सर्वैः सह मिलित्वा करणीयम् इति। व्यस्तैः इत्युक्ते पृथक्, इण्डिविजुवलि इति, पृथक् पृथक् मन्त्रणं करणीयम्। एवं रीत्या मन्त्रं मन्त्रयसे बुध, एवं रीत्या मन्त्रं इति। मन्त्रोद्दिष्टं चतुर्भिस्त्रिभिरेव वा कच्चित् समस्तैर्व्यस्तैश्च मन्त्रं मन्त्रयसे बुध। कच्चित्ते सफला वेदाः सफलाः क्रियाः, कच्चित्ते सफलादाराः, कच्चित्ते सफलं श्रुतम्। ते वेदाः सफलाः किं? तव क्रियाः सफलाः वा? सफलाः वेदाः इत्युक्ते वेदानां फलं प्राप्तव्यं, तत् फलं भवता प्राप्यते खलु। भवता इत्युक्ते भवता वा भवतः प्रजाभिर्वा वेदानां द्वारा यत् फलं प्राप्तव्यं तत्। तथैव कच्चित्ते सफलाः क्रियाः, क्रियाः इत्युक्ते तत्र क्रियाः वेदानुसारं याः क्रियाः क्रियन्ते ताः क्रियाः इति अपि स्वीकर्तुं शक्यते, अथवा सामान्यरूपेणापि ताः क्रियाः सफलाः किं? कच्चित्ते सफलादाराः, भवतः दाराः इत्युक्ते भवतः पत्न्यः सफलाः इत्युक्ते पुत्रवत्यः किं? कच्चित्ते सफलं श्रुतं शास्त्रम् इत्युक्ते अधीता विद्या या कापि सा विद्या सफला वा, श्रुतं सफलं वा, शास्त्रं सफलं वा इत्युक्ते भवतः शास्त्राध्ययनं सफलं
तस्मात् भवान् प्रयोजनं प्राप्नुवन्नस्ति खलु इति। कच्चित्ते सफला वेदाः, कच्चित्ते सफलाः क्रियाः, कच्चित्ते सफलादाराः, कच्चित्ते सफलं श्रुतम्। कैवते बुद्धिः यथोक्ता मम राघव, आयुष्या च यशस्या च धर्मकामार्थसंहिता। कच्चिदेषैव ते बुद्धिः यथोक्ता मम राघव। आयुष्या यशस्या च धर्मकामार्थसंहिता। कच्चिदेषैव ते बुद्धिः यथा। इदानीं मया यदुक्तं तथैव भवतः बुद्धिरस्ति वा इत्युक्ते तथैव भवतः चिन्तनम् अस्ति वा, एवमेव भवान् चिन्तनं करोति वा। यथा अहम् उक्तवान् एवं करणीयम् इति मम विचारान् सर्वान् अपि अहम् उक्तवान्, भवतः अपि चिन्तनम् एवमेव अस्ति वा। एतानि चिन्तनानि कीदृशानि, एषा बुद्धिः कीदृशी इति चेत् आयुष्या च यशस्या च धर्मकामार्थसंहिता। यानि चिन्तनानि सन्ति, यानि चिन्तनानि मया उक्तानि, तानि धर्मसंहिता अस्ति, अर्थसंहिताप्यस्ति, कामसंहिता। इत्युक्ते धर्मसंहिता इत्युक्ते धर्मनियमः, अर्थसंहिता इत्युक्ते अर्थनियमः, कामसंहिता इत्युक्ते कामनियमः। इत्युक्ते मया एतावत्पर्यन्तम् उक्तम्। पुनः एषा बुद्धिः, एतादृशं चिन्तनम् आयुष्या च, आयुष्या इत्युक्ते यस्मात् अथवा यतः आयुः जायते सा आयुष्या। इत्युक्ते या आयुः जनयति सा आयुष्या भवति, या यशः जनयति सा यशस्या। एवञ्च इदानीं मया उक्तानि एतानि चिन्तनानि, मया प्रदर्शिता एषा बुद्धिः आयुष्यशस्य अपि अस्ति। अतः एतेषां पालनं भवान् इति। कच्चिदेषैव ते बुद्धिः यथोक्ता मम राघव, आयुष्या च यशस्या च धर्मकामार्थसंहिता। यां वृत्तिं वर्तते तातः याञ्च नः प्रपितामहः, तां वृत्तिं वर्तसे कच्चित् या च शुभा या च सत्पथगा शुभा। यां वृत्तिं तातः वर्तते इत्युक्ते यादृशं मार्गं तातः अनुसृतवान्। तातः इत्युक्ते पिता, अस्माकं तातः दशरथः, पिता दशरथः अनुसृतवान्, तथैव याञ्च नः प्रपितामहः, नः अस्माकं प्रपितामहः यं मार्गम् अनुसृतवान्, तां वृत्तिं वर्तसे कच्चित्। तां वृत्तिम् इत्युक्ते तादृशीं प्रवृत्तिं, तादृशं चरितम् अथवा तादृशं गुणं भवान् अपि पालयन् अस्ति खलु। किमर्थम्? एतादृशी वृत्तिः, एतादृशः व्यवहारः शुभा तथैव सत्पथगा। सत्पथगा इत्युक्ते सन्मार्गे विद्यमाना, सन्मार्गानुसारी, तथैव शुभा, शुभकरी अस्ति। इत्युक्ते एषा वृत्तिः मया इदानीम् उक्ता, एषा वृत्तिः अस्माकं पित्रा दशरथेनापि वर्तिता, इत्युक्ते पालिता, अनुसृता, तथैव प्रपितामहेन। तत्र प्रपितामहः इत्युक्ते पितुः पितामहः, पितुः पिता प्रपितामहः इत्युक्ते। अत्र पिता इत्युक्तं प्रपितामहः इत्युक्तं तत्र मध्ये पितामहोऽपि अन्तर्भवति। यतोहि तत्र रघुवंशीयाः सर्वैव आसन् इति वदन्ति। तेन कारणेन एतैः सर्वैरपि या वृत्तिः अनुसृता पथगा अस्ति, शुभा अपि अस्ति।
अतः एतस्याः वृत्तेः अनुसरणं भवानपि करोतु इति। कच्चित् स्वादु कृतं भोज्यम् एको नाश्नासि राघव कच्चिदाशं समानेभ्यः मित्रेभ्यसि। अतीव गभीरान् एतान् सर्वान् अपि विषयान् उक्त्वा एकमत्यन्तं हृद्यम् एकं विषयं वदति अन्ते। कच्चित् भोज्यम् एकः नाश्नासि राघव। एतावत्पर्यन्तं तत्र राजकार्यसम्बद्धम् अथवा राजनीतिसम्बद्धं सर्वम् उक्तवान्। इदानीम् एतस्मात् किञ्चित् भिन्नं विषयं तत्र वदति। स्वादुकृतं भोज्यं, स्वादुकृतम् इत्युक्ते रुचिकरम् इत्यर्थः। तत्र स्वादुकृतम् इति तत्र कृतम् इत्यस्य कोऽपि विशेषार्थः नास्ति। स्वादुकृतम् इत्युक्ते रुचिकरम् इति। स्वादुकृतं भोज्यं, रुचिकरं भोज्यम् एकः नाश्नासि राघव। त्वम् एकाकी न अश्नासि खलु, त्वम् एकः एव तत् न खाद। कच्चिदाशंसमानेभ्यः मित्रेभ्यः सम्प्रयच्छसि। आशंसमानेभ्यः मित्रेभ्यः, आशंसमानाः इत्युक्ते हितैषिणः इति। आशंसमानानि मित्राणि इत्युक्ते हितैषीणि मित्राणि अथवा हितैषिणः सुहृदः। एवञ्च आशंसमानेभ्यः मित्रेभ्यः सम्प्रयच्छसि खलु इत्युक्ते इष्टमित्रेभ्यः, भवतः मित्रेभ्यः भोज्यं ददाति खलु इत्युक्ते तेभ्यः दत्त्वा तैः सह एव भोजनं करोति खलु इति। इत्युक्ते भोजनम् एकाकिना न कर्तव्यम् इति अत्र आशयः। इष्टमित्राणि यानि सन्ति अथवा इष्टबान्धवाः ये सन्ति तैः सह भोजनं कर्तव्यम् इति। कच्चित् स्वादु कृतं भोज्यम् एको नाश्नासि राघव कच्चिदाशं समानेभ्यः मित्रेभ्यः सम्प्रयच्छसि इत्युक्त्वा राजा तु तत्र वृत्तस्य परिवर्तनं जातम्। राजा तु धर्मेण हि पालयित्वा निर्दण्डधरः प्रजानाम् अवाप्य कृत्स्नां वसुधां यथावत् इतश्च्युतः स्वर्गमुपैति विद्वान्। कृत्स्नां वसुधां यथावत् इतश्च्युतः स्वर्गमुपैति विद्वान्। राजा तु धर्मेण हि पालयित्वा महीपतिः दण्डानाम्। दण्डधरः महीपतिः राजा धर्मेण पालयित्वा। तत्र दण्डधरः महीपतिः तत्र प्रजानामिति प्रजानाम् इत्यपि अन्वयः कर्तुं शक्यते। तत्र तथैव अन्वयः करणीयः भवति। इदानीं प्रजानां राजा कीदृशः राजा? महीपतिः। दण्डधरः महीपतिः इत्युक्ते मह्याः पतिः इति राज्ञः विशेषणं तत्। तथैव दण्डं धरति इति दण्डधरः। तादृशः राजा धर्मेण प्रजानां पालयित्वा इत्युक्ते प्रजाः पालयित्वा इति। अवाप्य कृत्स्नां वसुधां यथावत् कृत्स्नां वसुधां इत्युक्ते इदानीं एतावत्पर्यन्तं ये गुणाः उक्ताः, एतावत्पर्यन्तं ये धर्मनियमाः राजनियमाः उक्ताः, सर्वेषां पालनं यः करोति सः कृत्स्नां वसुधाम् अवाप्य समग्रां पृथिवीं प्राप्य इतः च्युतः स्वर्गम् उपैति विद्वान्। तादृशः विद्वान् इत्युक्ते प्रज्ञावान् ज्ञानी। तादृशः इतः च्युतः इत्युक्ते इतः मरणं प्राप्य इतः यदा गच्छति तदा कुत्र गच्छति? स्वर्गम् उपैति, स्वर्गं प्राप्नोति इत्युक्ते परमसुखस्य स्थानं प्राप्नोति। तेन एते सर्वेपि धर्माः पालनीयाः।
एतान् धर्मान् भवान् पालयन्नस्ति खलु इति रामः भरतं पृच्छति। वस्तुतः एतावत्पर्यन्तं भरतः स्वयं किमपि न उक्तवान्। भरतः किमर्थम् आगतवान् इत्यपि रामः न पृष्टवान्। इत्युक्ते एतत् किं दर्शे तत्र अयोध्यायाः शासनम् इदानीं कथं प्रचलति सम्यक् इति विषये रामस्य अतीव चिन्ता आसीत् इति एतेन ज्ञायते। यदा भरतः दृश्यते तदानीम् अनुक्षणम् अन्यत् सर्वं न पृच्छति। आदौ तत्र सर्वे कथं सन्ति इति पृच्छति। दशरथ तत्र माता कथमस्ति इति एवं सर्वेषामपि कुशलं। किन्तु भवान् किमर्थम् आगतवान् इति तस्मात् अनन्तरम् एषः न वदति। साक्षात् तत्र राजधर्मस्य बोधनम् इत्युक्ते प्रायः रामः सर्वदापि तत्र अयोध्यायां शासनं कथं भरतः तत्र, यतोहि भरतः एतावता राजा जातः स्यात् इत्येव रामः चिन्तितवान्। तेन कारणेन सः एषः कथं कुर्वन् अस्ति इति तस्य प्रायः चिन्ता आसीत् इति मन्ये। अतः एतत् सर्वमपि सः पृच्छति इति अत्र समाप्यते। 100तमः सर्गः एषः। अत्र अयोध्याकाण्डे इतोपि 8 सर्गाः सन्ति। अयोध्याकाण्डे आहत्य 8 सर्गाः सन्ति। तत्र एषः 100तमः सर्गः। अस्तु, सन्देहाः सन्ति चेत् प्रष्टुमर्हन्ति। मया यद् वक्तव्यं तत् उक्तं। हा भगिनि, पृच्छतु। दाराः इति नित्यबहुवचनं खलु? हा सत्यं, दाराः इति नित्यबहुवचनं। यतः भरतस्य एका एव पत्नी अस्ति। सत्यं सत्यं। हा, तत्र भरतस्य एका एव पत्नी, किन्तु दाराः इति तत्र बहुवचने एव प्रयोगः कर्तव्यः इति। किन्तु भरतस्य एका पत्नी इति वयं रामस्य विषये यथा चिन्तयामः तथा सर्वत्रापि वयं चिन्तयितुं न शक्नुमः। तत्र रामः एकपत्नीव्रतिष्ठः अथवा एकपत्नीव्रतस्थः इति प्रसिद्धिः किमर्थम् आगता तस्य इत्युक्ते तस्मिन् काले प्रायः सर्वेषामपि राज्ञां बह्व्यः पत्न्यः आसन्। कदाचित् तत्र यासां पत्नीनां प्रसिद्धिः अस्ति ताः प्रमुखाः भवन्ति। यथा इदानीं दशरथस्य 3 पत्न्यः इति तत्र तिसॄणां नामानि वयं जानीमः। कौसल्या, सुमित्रा, कैकेयी इति एवं तिसॄणां नामानि जानीमः। किन्तु दशरथस्य एताः 3 विहाय सार्ध पत्न्यः आसन् इति तत्र रामायणे अस्ति। शतम् इत्युक्ते 350 तावत् पत्न्यः तस्य आसन् इति। एताः 3 मुख्याः। तथैव तस्य विषये पुनः पुनः एकपत्नीव्रतस्थः इति उच्यते इत्यस्य अर्थः एतं न पालयन्ति स्म इत्यपि वयं चिन्तयितुं शक्नुमः। इत्युक्ते भरतः स्पष्टरूपेण कुत्रापि किमपि नोक्तं। तस्य पत्नी इत्युक्ते अधिकृतरूपेण सा एव तस्य पत्नी स्यात्। अन्याः पत्न्यः एव तस्य नासन् इति वयं निश्चयेन वक्तुं न शक्नुमः। इत्युक्ते तस्मिन् काले तत्र राजानः बहुवल्लभाः इति। तत्र महाभारते वयं सामान्यतः जानीमः अर्जुनस्य बह्व्यः पत्न्यः आसन् इति। तेषां पाण्डवानामपि बह्व्यः द्रौपदीं विहाय अन्याः अपि पत्न्यः आसन् इति ज्ञायते। तत्र उल्लेखः अस्ति। भीमस्य हिडिम्बा इति अन्या आसीत्। तत्
वयमेव जानीमः, किन्तु नकुलसहदेवयोः तथैव युधिष्ठिरस्यापि द्रौपदीं विहाय अन्याः अपि पत्न्यः आसन् इति एवं ज्ञायते महाभारते। अतः अत्र भरतस्य एका एव पत्नी एषः इत्युक्ते दाराः इति एका बहुवचनप्रयोगः इति चिन्तनीयं नास्ति। एका चेदपि बहुवचनप्रयोग दारशब्दः प्रयुज्यते चेत् बहुः क्रियते, किन्तु तत्र मम कथनस्य तात्पर्यं किम् इत्युक्ते तत्र एका एव भवेदिति नियमः नास्ति इति। किन्तु तत्र माण्डवी एका एव चेदपि दारशब्दस्य प्रयोगे क्रियमाणे बहुवचने एव तस्य प्रयोगः क्रियते। अस्तु महोदय, धन्यवादः। अस्तु, प्रतिमा भगिनी किमपि वक्तुम् इच्छति? ಐವತ್ತು ಹೆಂಡತಿಯರು ಮತ್ತು ಮೂರು ಸುಮಿತ್ರೆ ಅಂದ್ರೆ ಅವರಿಗೆ ಮಕ್ಕಳಾದರೂ ದಶರಥನಿಗೆ ಅದು ಅದಾಗೋದಿಲ್ವಾ? ಅಂದ್ರೆ ಅವರು ಪಟ್ಟಕ್ಕೆ ಬರ್ಲಿಕ್ಕೆ ಆಗುದಿಲ್ವಾ? तत्र अहं वस्तुतः तत्र एतद्विषये स्पष्टम् अहमपि न जानामि। एषः प्रश्नः मम मनसि अपि अस्ति। तत्र तावत्यः पत्न्यः तत्र आसन् इत्युक्ते तासामपि तत्र शान्ता इति एका पुत्री अपि दशरथस्य आसीत् इति तत्र रामायणे अस्ति खलु। कदाचित् तत्र एतासां तिसॄणां एताभ्यः तिसृभ्यः भिन्नाः अन्याः याः पत्न्यः आसन् तासु कस्याश्चित् पुत्री स्यात्। एवमेव इतोपि अन्येपि भवितुमर्हन्ति, किन्तु तत्र एकोऽपि नास्ति इति तु तत्र कस्यापि अन्यः पुत्रः नासीत् इति तु तथा भवितुमेव नार्हति। दशरथः अपुत्रः खलु, तथा एव पुत्रकामेष्टि यागः क्रियते खलु। सो अन्य पत्नीनां पुत्रः अपि नास्ति। किन्तु पुत्रकामेष्टि यागात् पूर्वमेव तत्र शान्ता इति आसीत् खलु। वाल्मीकि रामायणे अस्ति वा शान्ता? न, वाल्मीकि रामायणे नास्ति शान्ता अस्य। अस्ति खलु, अन्य रामायणे अस्ति। न वाल्मीकि रामायणे अस्ति। ओके, शान्तां सः दत्तकरूपेण दत्तवान् अन्यस्मै। इत्युक्ते शान्तायाः पालनम् अन्यः कश्चित् करोति स्म। इत्युक्ते दशरथस्य मित्रम् अन्यः कश्चित् राजा करोति स्म। किं रोमपादः इति प्रायः तस्य नाम, तथा स्मराम्यहम्। आमां तदेव महोदय, रोमपादः। तस्मै सः दशरथस्य मित्रं तस्मै एषः दत्तवान् आसीत्। अतः दशरथस्य तत्र अन्यासां पत्नीनाम् अपत्यानि स्युः तत्र, किन्तु तेषां किमर्थं तत्र उत्तराधिकारः नास्ति इति तद् अहं न जानामि। ಅಲ್ಲ, ಅವರಿಗಾದರೂ ಮಕ್ಕಳು ಇವರಿಗೆ ಮಾತ್ರ ಆದ್ರೆ ಮಾತ್ರ ರಾಜರಾಗ್ತಾರೇನು ಅಲ್ವಾ? तदेव तत्र नियमः कः तत्र किं तस्मिन् काले कः नियमः आसीत् इति अहं न जानामि। ಅದೇ ಅಂದ್ರೆ ಪಟ್ಟದ ರಾಣಿಯರಿಗೆ ಮಾತ್ರ ಮಕ್ಕಳಾದರೆ, ಗಂಡು ಮಗು ಆದರೆ ಮುಂದಿನ ಉತ್ತರಾಧಿಕಾರಿ ಆ ರೀತಿ ಇರಲೂಬಹುದು ಅಂತ ನನ್ನ ಭಾವನೆ. ಧನ್ಯವಾದ ಮಹೋದಯ.
अन्ये केऽपि प्रष्टुमिच्छन्ति वा? नास्ति महोदय, धन्यवादः। गीता भगिनी, राधा भगिनी, प्रश्नः नास्ति भोः। नास्ति वा? नोएमी भगिनी, प्रश्नः नास्ति, धन्यवादः। अस्तु, तर्हि अग्रे अस्माभिः अग्रिमसप्ताहे न भविष्यति कक्षा। ततः अग्रिमसप्ताहे वयं पुनः पठामः। तत्र नूतनमेकं क्षेमेन्द्रः इति कश्चित् काश्मीरस्य कश्चित् कविः, तस्यापि काव्यानि बहूनि सन्ति। वस्तुतः तस्य काव्यानि तथा प्रसिद्धानि न सन्ति, किन्तु कानिचन उत्तमानि काव्यानि सन्ति। तेषु दर्पदलनम् इति एकं काव्यम् अन्यतमम्। तत्र दर्पदलनम् इत्युक्ते अहङ्कारस्य नाशनम् इत्यर्थः। इत्युक्ते तत्र मनुष्याणां यस्मिन् यस्मिन् विषये अहङ्कारः भवितुमर्हति, तत्र सः अहङ्कारः कथं मूर्खतापूर्णः अथवा कथं व्यर्थः, कथं तस्य किमपि महत्त्वं नास्ति, तत् मूल्यरहितं महत्त्वहीनं, तत् कथम् इति सः तत्र विविधैः दृष्टान्तैः विविधाभिः कथाभिः तत्सर्वं दर्शयति। तत्र उत्तमानि दृष्टान्तानि सन्ति। अतीव स्वारस्यकररीत्या सः अहङ्कारस्य खण्डनं करोति, अहङ्कारस्य नाशनं करोति। तत्र धनविषये अहङ्कारः भवितुमर्हति, कुलविषये अहङ्कारः भवितुमर्हति, विद्याविषये अहङ्कारः भवितुमर्हति, रूपविषये भवितुमर्हति, अधिकारविषये भवितुमर्हति। एवं विविधैः कारणैः मनुष्याणां यः अहङ्कारः सम्भवति तस्य अहङ्कारस्य नाशनं करोति। दर्पदलनम् इति तस्य काव्यस्य नाम। तत् स्वीकुर्मः। तर्हि अन्यत् किमपि प्रष्टव्यं नास्ति चेत् शान्तिमन्त्रम् उक्त्वा समापयामि। महोदय, एवमेव वदामि, ह्यः शतावधानिना गणेश महोदयेन रामायणहृदयम् अयोध्याकाण्डम् इति तत् श्रुतवती। तत्र कच्चित् सर्गस्य अपि सः किञ्चित् उक्तवान् आसीत्। तथा अहं बहु सन्तुष्टा अभवम्। अहमपि जानामि एतत् इति मनसि एव भवते कृतज्ञता दत्ता मया। वदन् आसीत् इति अवगतवती। तस्य अहमपि श्रुतवान् तस्य भाषणमद्य। इत्युक्ते ह्यः श्रोतुं न शक्तवान्, लैव् श्रोतुं न शक्तवान्, इदानीम् अद्य प्रातः श्रुतवान्। तत्र सम्यक्। तर्हि शान्तिमन्त्रम् उक्त्वा अहं समापयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय, धन्यवादः। सो अग्रिमकक्षा आगस्ट् मासे एव। आगस्ट् मासे। श्रीवाणी भगिनी तत्र दिनाङ्कादिकं सर्वं श्रीवाणी भगिनी सूचयति कदारभ्य इति। इत्युक्ते अग्रिमसप्ताहे तु नास्ति, तावत्तु स्पष्टं। ततः अग्रे कदा आरम्भः इति श्रीवाणी भगिनी सूचयिष्यति। धन्यवादः। शुभरात्रिः। धन्यवादः महोदय। शुभरात्रिः।
धन्यवादः महोदय। शुभरात्रि। धन्यवादः। शुभरात्रिः। धन्यवादः। शुभरात्रि। शुभरात्रिः।